नमो नमः प्रिय छात्राः अद्य वयम् अष्टम कक्षायाः दीपिकामिति पाठ्यपुस्तकस्य सप्तमं पाठं मंजुलमंजूषा सुन्दरसुरभाषा इति पठामः। प्रिय छात्राः अद्य श्रावणी पूर्णिमा अपि अस्ति। अस्मिन्नेव दिवसे रक्षाबन्धनस्य संस्कृतदिवसस्य च आयोजनं क्रियते। केचन उत्सवाः गृहेषु मन्यन्ते, केचन च विद्यालयेषु आयोज्यन्ते। विद्यालयेषु आयोज्यमानेषु उत्सवेषु अनेकान् कार्यक्रमान् आचरामः, यथा क्रीडाप्रतियोगिता, नृत्यं, गीतगायनम्, अन्त्याक्षरी इत्यादयः। एतेषु कार्यक्रमेषु वयं भागं गृह्णीमः। यदि भवन्तः अपि गीतगायनप्रतियोगितायां भागं ग्रहीतुम् इच्छन्ति तर्हि भवन्तः अभ्यासं कर्तुं सिद्धाः भवन्तु। तदर्थम् अधुना एव अभ्यासं कारयितुं सज्जः अस्मि। अर्थात् अहं गायामि, भवन्तः अनुगायन्तु। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा। अयि मातास्तव पोषण क्षमता मम वचनातीता सुंदर सुरभाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा। वेद व्यास वाल्मीकि मुनीनां कालिदास बाणादि कवीनां पौराणिक सामान्य जनानां जीवनस्य आशा सुंदर सुरभाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा सुंदर सुरभाषा। श्रुति सुख निनदे सकल प्रमोदे स्मृति हित वरदे सरस विनोदे गतिमति प्रेरक काव्य विशारदे तव संस्कृति रेशा सुंदर सुरभाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा सुंदर सुरभाषा। नवरस रुचिरालंकृति धारा वेद विषय वेदांत विचारा वैद्य व्योम शास्त्रादि विहारा विजयते धरायां सुंदर सुरभाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा सुंदर सुरभाषा सुंदर सुरभाषा। प्रिय छात्राः अस्मिन् काव्य सौंदर्य युक्ते सुमधुर गीते संस्कृत भाषायाः अनुपम महत्वं सुस्पष्टतया निरूपितम् अस्ति। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा। अयि मातास्तव पोषण क्षमता मम वचनातीता सुंदर सुरभाषा। अन्वयः त्वं मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभाषा असि। अयि मातः तव पोषण क्षमता मम वचनातीता अस्ति। भावार्थः संस्कृत भाषा अतीव सुंदर भाषा,
देवभाषारूपेण च सुप्रसिद्धा अस्ति। मुनयः अस्याः संस्कृतभाषायाः विकासं कृतवन्तः। एषा भाषा भूयिष्ठानां भारतीयभाषाणां तथा विश्वस्य बहूनां भाषाणां च जननी अर्थात् मूलभाषा अथवा पोषिका भाषा वा अस्ति। बहवः कवयः काव्यरचनया अस्याः सौन्दर्यं वर्धितवन्तः। कोमलपदावल्या परिपूर्णा एषा ज्ञानपेटिका अस्ति। संस्कृतभाषा स्वपदावलिभिः अन्याः भाषाः ज्ञानं विज्ञानं च परिपोषयति। संस्कृतभाषायाः गौरवं वर्णातीतम् अस्ति। वेदव्यासवाल्मीकिमुनीनां कालिदासबाणादिकवीनां पौराणिकसामान्यजनानां जीवनस्य आसा सुन्दरसुरभाषा। अन्वयः त्वं वेदव्यासवाल्मीकिमुनीनां कालिदासबाणादिकवीनां पौराणिकसामान्यजनानां जीवनस्य आशा असि। त्वं सुन्दरसुरभाषा असि। भावार्थः संस्कृतभाषा अतिरमणीय भाषा अस्ति। वाल्मीकि, वेदव्यास इत्यादयः मुनयः रामायण, महाभारत, पुराणादीन् ग्रन्थान् रचितवन्तः। कालिदास, बाणभट्ट प्रभृतयः विशिष्टाः कवयः अपि उपादेयानि काव्यानि रचितवन्तः। प्राचीनकालादेव आरभ्य इदानीं यावत् सामान्यजनानां जीवनं संस्कृतभाषया रचितैः काव्यैः प्रभावितम् अस्ति। संस्कृतभाषा बहूनां लक्ष्याणां प्रापिका अस्ति। अतः संस्कृतभाषा सुन्दरभाषा अस्ति। श्रुतिसुखनिनदे सकलप्रमोदे स्मृतिहितवरदे सरसविनोदे गतिमतिप्रेरक काव्यविशारदे तव संस्कृतिरेषा सुन्दरसुरभाषा। अन्वयः हे श्रुतिसुखनिनदे सकलप्रमोदे स्मृतिहितवरदे सरसविनोदे गतिमतिप्रेरक काव्यविशारदे तव एषा संस्कृतिः अस्ति। त्वं सुन्दरसुरभाषा असि। भावार्थः वस्तुतः रमणीया देवत्वविधायिनी संस्कृतभाषा संस्कृतेः जननी सदृशी अस्ति। संस्कृतभाषायाः ध्वनिश्रवणेन सुखं वर्धते। सर्वे जनाः आनन्दिताः भवन्ति। संस्कृतभाषा वररूपेण संस्कारजन्यं ज्ञानं प्रयच्छति। सरसं विनोदभावं च प्रकाशयति। मानवजीवने उत्तमां गतिं बुद्धिं च प्रददाति। काव्यशास्त्रपरिपूर्णा संस्कृतभाषा अस्माकं संस्कृतिं रक्षति प्रसारयति च। नवरसरुचिलालङ्कृतिधारा वेदविषयवेदान्तविचारा वैद्यव्योमशास्त्रादिविहारा विजयते धरायां सुन्दरसुरभाषा। अन्वयः नवरसरुचिरा अलङ्कृतिधारा वेदविषय वेदान्तविचारा वैद्यव्योम शास्त्रादिविहारा धरायां सुन्दरसुरभाषा विराजते। भावार्थः संस्कृतकाव्यशास्त्रेषु श्रृंगार, हास्य, करुण, रौद्र, वीर, भयानक, बिभत्स, अद्भुत, शांत प्रभृतयः नवसंख्याकाः रुचिराः रसाः सन्ति। शब्दार्थपूर्णाः विविधाः अलङ्काराः शोभन्ते। वेद, उपनिषद, वेदांत, पुराणादीनां विचाराः जनान् अभिप्रेरयन्ति। चिकित्सा, विज्ञान, खगोलशास्त्रादिभिः सह संस्कृतभाषा पृथिव्यां विहरति। एवं संस्कृतभाषा सर्वत्र विजयते। अन्ते अद्यतनीयम् एतत् सत्रं भवतां समेषां कृते उपयोगी स्यात् इति उक्त्वा अहं विरमामि। धन्यवादाः। नमो नमः। वदतु संस्कृतं, जयतु भारतम्।